नित्यहृदयं ध्यानं ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणा सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटीहारिहिरण्मयवपुर्धृतचङ्कचक्रः स्तोत्रं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्या युद्धाय समुपस्थितम् दैवत्तच्च समागम्य द्रष्टुमभाग्यतोरणम् उपगम्या भविद्रामा मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यमक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायार्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरघनान् लोकान् पातिगवस्तिभिः एष ब्रह्म च विष्णु शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमत्सो मोह्यपापन्तिः पितरो वसवस्याध्या अश्विनौ मरतो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुहुर्हिरण्यधेता दिवाकरः हरिदच्छ्वस्सहर्चाच्ची सप्तसप्तिर्मरीर्चिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरोस्तपवनो भास्करो रविः अग्निर्गगर्भोदिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथास्तमो भेदी रुग्यजुसामपारगः गणावृष्टिरम्फां मित्रो विन्द्यवितिप्लवम्बवः आतपि मण्डली मृत्युः पिङ्गलस्सर्वतपानः रविर्विश्वो महातेजारक्तिस्सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनमोऽस्तु ते, ते नमः पूर्वाय गिरिये पश्चिमे गिरये नमः ज्योतिर्घनानां पतये दिनाधिपतये नमः जयाय जय भद्राय हार्यश्वय नमो नमः हा। नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय साराङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः ब्रह्मेशनाच्युतेशाय सूर्यादादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः हरये विश्वकर्मणे नमस्तेमो विज्ञाय रवये लोकसाक्षिणे नाशयत्येष वै भूतं तदिव सृजति प्रभुः पायत्येज तपत्येषा वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिन्तिष्ठतः एष शैवाग्निहोत्रं च फलं शैवाग्निहोत्रिणां वेदाच्च क्रतवच्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एव एवमापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कच्छिन्नावसती दति राघवा पूजयस्वैनमेकाग्रो देवदेवं जगत्प्रतिम् एतत् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्ता तदा गस्त्यो जगमञ्च यतागतम् एतच्छुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मतत्मावान् आदित्याम् आदित्यं प्रेक्ष्य तु परमं हर्षमा वप्तवान् त्रिराचम्य शुशिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय जयार्दं समुपागतं सर्वयत्नेन महता वदे तस्य द्रुतोऽभवत् अतरविरवदन्निरीक्ष्य रामम् उदितमानः परमं प्रहृष्यमानः निशिशरपतिसंशयं विदित्वा सूरघनमद्य गतो वचः सर्वेति ॐ सूर्यदेवाय नमः